అందరికీ నమస్కారము. అథర్వవేద శౌనక శాఖ మొదటి 2 సూక్తాలు చెప్తాను. వీడియో మొదటి నుంచి చివరి వరకు స్కిప్ చేయకుండా చూడాలని మనవి. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రావస్తమం ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसादानम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामावित्रियावतो श्रीमन्महागणाधिपतये नमः. श्रीमहासरस्वत्यै नमः. श्रीगुरुभ्यो नमः. हरिः ओम. गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः. अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः. सरस्वती नमस्तुभ्यं वरदे कामरूपिणे विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा. गणनाथ सरस्वती रविशुक्रबृहस्पतिं पञ्चैतांसं स्मरेन्नित्यं वेदवाणी प्रवर्तते. श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्. अथर्वणां चन्द्रमा देवतं तदेव ज्योतिः सर्वाणि छन्दांस्यापस्थानं शन्नो देवीरभिष्टज इत्येवमादिं कृत्वा अथर्ववेदमधीयते. शन्नो देवीरभिष्टाय आपो भवन्तु पीतये संयोरभिस्रावन्तु नः. श्री अथर्ववेदपुरुषाय नमः. श्रीगुरुभ्यो नमः. हरिः ओम. ये त्रिसप्ताः पारियन्ति विश्वारूपाणि बिभ्रातः वाचस्पतिर्बलात् तेषां तन्वो अद्य दधातु मे. पुनरेहि वाचस्पते देवेन मनसा सह वसोष्पते निरामयमय्येवास्तु मयि श्रुतम्. इहैवाभिवितानोभे आर्त्नीवत्यजा वाचस्पतिर्नियच्छतु मय्येवास्तु मयि श्रुतम्. उपाहूतो वाचस्पतिरुपास्मान् वाचस्पतिर्ह्वजताम्. संश्रुतेनागमे महिमा श्रुतेन विराधिषे. विद्मा शरस्य पितरं पर्जन्यं भूरेढायसं विद्माश्वस्य मातरं पृथिवीं भूरे वर्पसं. ज्याके परेणो नमास्मानन्तन्वं कृथे वीडुर्वरीयोरातीरपद्वेषां स्याक्रोधे. वृक्षं यद्गावः परिषस्वजानानुस्फुरं शरमर्चन् त्रियुभुं शरोमस्मद्या वयदिद्युमिन्द्रा. यथाद्याञ्च पृथिवीञ्चान्तस्तिष्ठाति तेजानम् एवारोगञ्च स्रावञ्चान्तस्तिष्ठतु मुञ्जयते. ओम.